श्रीपादुकासहस्रं नादपद्धतिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रुतीनां भूषणानां ते शङ्के रङ्गेन्द्रपादुके मितः संघर्षसञ्जातं रजः किमपि सिञ्चितं मुरभिन्मणिपादुके भवत्याः स्तुतिमाकर्णयतां मया निबद्धाम् अवधीरयसीव मञ्जुनादैः अचमत्कारवचांसि दुर्जनानां विहितेषु अभिवादनेषु वेदैः गमनोदीरित गर्भरत्ननादा मधुरं मधुवैरिपादरक्षे भवती प्रत्यभिवादनं विधत्ते स्वधते किमिहैव रङ्गनाथः मयि तिष्ठन् यदि वा पदे परस्मिन् इति पृच्छसि देवि नूनमस्मान् मधुरैस्त्वं मणिपादुके निनादैः अवरोधगतस्तय रङ्गभर्तुः गतिषु व्यञ्जित गर्भरत्ननादा प्रतिसंलवपसीव पादुके त्वं कमलानूपुर मञ्जुषिञ्चितानां मुरभिश्चरणारविन्दरूपं
मुरभिच्चरणारविन्दरूपम् महितानन्दमवाप्य महितानन्दमवाप्य पूरुषार्थम् अनघैः मणिपादुके निनादैः अहमन्नाद इतीव गायसि त्वम् मधुवैरी पदाम्बुजं भजन्ति मणिपादावनी मञ्जुषिञ्चितेन पटसीव मुहुः स्वयं प्रजानाम् अपरोपज्ञम् अरिष्टशान्तिमन्त्रम् श्रुतिभिः परमम् पदं मुरारेः अनिधङ्कारम् अनेवमित्युपात्तम् इदमित्थमिति ब्रवीषि नूनम् मणिपादावनी मञ्जुभिः प्रणादैः मुनयः प्रणिधान सन्निरुद्धे हृदि रङ्गेश्वर रत्नपादुके त्वां विनिवेश्य विभावयन्त्यनन्याः प्रणवस्य प्रणिधिं तव प्रणादम् मधुरं मणिपादुके प्रवृत्ते भवती रङ्गपतेः विहारकाले अभयार्थनया समभ्युपेतान् अविसंवादयतीव मञ्जुनादैः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।